ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे स्मः। अस्य प्रकरणस्य 12 पाठः गतपाठः सम्पन्नः। तस्मिन् पाठे नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु इति सूत्रमादाय अस्माकं विचारः प्रवृत्तः। तत्र च सर्वादौ नाम पदस्य चरमावयवे कर्तव्ये इति यः सूत्रार्थः कृतः अस्ति तस्य सूत्रार्थस्य करणस्य नाम तादृशसूत्रार्थकरणस्य किं प्रयोजनं तस्मिन् तस्य प्रयोजनस्य अस्माभिः तत्र विशेषः यः विगतपाठे आरब्धः आसीत् तस्य उपसंहारः कृतः। नाम तत्र एषो यन् हसति इति यद् उदाहरणं वर्तते तद् उदाहरणं पदान्तविधौ इत्यस्य तत्र उत्वविधौ नाम उत्वविषये नाम तत्र अन्तिमा पङ्क्तिः आसीत् एवञ्च पदान्तविधौ इत्यस्य एषो यन् इत्येतद् उत्वविषये तु उदाहरणं भवति। अपि च सुलोपविषये तु तत्र प्रत्युदाहरणमेव भवति इति भाष्ये स्पष्टतया उक्तं वर्तते। भाष्यप्रदीपोद्योते च इतोपि तत्र स्पष्टतया अत्र विस्तरेण विचारविमर्शः कृतः वर्तते इति अस्माभिः तत्र दृष्टम्। तदनन्तरं पदान्तविधौ कानि सन्ति कौ स्तः इति उदाहरणद्वयम् अस्माभिः साधितं। यद्यपि व्याख्यात्रा तत्र उक्तं यत् पदान्तविधौ कानि सन्ति इत्याद्युदाहरणम् अनुपदमेव मूले स्पष्टीभविष्यति नाम मूले कौमुद्याः मूले एव अग्रे तत्र स्पष्टीकरणं करिष्यते इति। द्विर्वचने तत्र परनिमित्तः अजादेशः स्थानिवन्न भवति इत्यस्य उदाहरणम् अस्माभिः सूधय उपास्यः इति विचारितमेव दृष्टमेव। तत्र च विशिष्टया भाषया अथवा विशिष्टया शैल्या तत्र अस्य उदाहरणस्य समन्वयनं व्याख्यात्रा कृतं। तदनन्तरम् अस्माभिः वरे नाम वरच प्रत्यये सति परनिमित्तः अजादेशः स्थानिवन्न भवति इत्यस्य उदाहरणं दृष्टं। तत्र यायावरः इति उदाहरणं दृष्टं। यायावरः इत्यत्र ज्ञातं यत् तत्र अजाद्यार्धधातुकम् आश्रित्य आतो लोप इति च इति आकारलोपे कर्तव्ये अल्लोपः न स्थानिवत् इति नाम अल्लोपः स्थानिवन् न भवति इति अस्माभिः तत्र दृष्टं। किञ्च तत्र यङः यः य वर्तते तस्य यकारस्य लोपो योर्वलित्यनेन लोपः भवतु एतदर्थमपि तत्र परनिमित्तः अजादेशः यः वर्तते सः स्थानिवन्न भवति इति अस्माभिः नपदान्तसूत्रस्य तत्र यलोपपक्षे उदाहरणं दृष्टं। नैव वरच प्रत्यये परतः उदाहरणं दृष्टं। यलोपपक्षे तु उदाहरणं तत्र दृष्टं यातिः इति। तत्र या धातोः यङि द्वित्वं ततः क्तिच् प्रत्ययः ततः अतो लोपः इत्यनेन अकारस्य लोपः तदनन्तरं लोपो व्योर्वलित्यनेन यकारस्य लोपः तदनन्तरं तत्र आतो लोप इति च इत्यनेन या इत्यत्र आकारस्य लोपः तदनन्तरं पुनः लोपो व्योर्वलि इत्यनेन यकारस्य लोपे सति यातिः इति रूपं साधितं। तत्र अल्लोपः यलोपे कर्तव्ये स्थानिवन्न भवति इति अस्माभिः दृष्टं। तेन यातिः इति यङन्तप्रयोगः अपि भवति सिद्धः इत्यर्थः।
एतावद्विचार्य तत्र अग्रिमः कश्चन विचारः उपस्थापितः, नाम वायवोः इति रूपे कश्चन विशेषः अग्रे उच्यमानः वर्तते। नाम यलोपसम्बन्धविषये एव तत्र काचित् आपत्तिः उपस्थापयिष्यते, तस्याः च निरासः युक्त्या करिष्यते। तत्र वायवोः इत्यस्य रूपस्य सिद्धिः अस्माभिः गतपाठे कृता एव। वायु ओस् इत्यवस्थायां वायु इत्यत्र विद्यमानः यः उकारः तस्य यणादेशः भवति। केन भवति इति चेत् इको यणचि इत्यनेन भवति। अतः वायवोः इत्यस्य षष्ठी द्विवचनस्य सप्तमी द्विवचनस्य च अस्माभिः रूपसिद्धिः कृता। विशेषस्तु अस्मिन् पाठे अस्ति द्रष्टव्यः। समीचीनम्। आम्, तर्हि कः तत्र विशेषः इति चेत् तद् इतः परम् अग्रिमे पाठे अस्माभिः चर्चिष्यते। एवञ्च त्रयोदशः पाठः अत्सन्धिप्रकरणस्य अधुना भवति आरब्धः। पश्यन्तु किं कथयति तत्र। अन्तिमा पङ्क्तिः अस्माभिः गतपाठे अत्र अल्लोपो यलोपे कर्तव्येन स्थानिवत् इति पठिता आसीत्। ततः अनन्तरं पश्यन्तु, न च वायवोः इत्यत्रापि लोपो व्योर्वलि इति यलोपे कर्तव्ये उकारादेशस्य वकारस्य स्थानिवत्वनिषेधः स्यादिति वाच्यम् इति। नाम एवं न वक्तव्यम्। अस्तु, अत्र आपत्तिः का अस्ति तद् पङ्क्तेः अभिप्रायानुसारं पश्यामः। वायु ओस् इत्यवस्थायाम् उकारस्य स्थाने वकारादेशः कृतः इति वयं जानीमः। आदेशः कः? व इति। एवं खलु, स च यणादेशः, नाम यणरूपः आदेशः। स्थानी कः इति चेत् उ। तर्हि आदेशः स्थानिवत् स्यात् इति आदौ उच्यते, परन्तु अनल्विधौ, नाम अल्विधौ न भवति इति उच्यते। समीचीनम्। वस्तुतः अत्र आपत्तिः का? वकारे परे यकारस्य लोपः स्यात्। एवं वा न वा? केन? लोपो व्योर्वलि। व्योः लोपः स्यात् वल्परकत्वे। एवञ्च यणादेशानन्तरं यः वकारः लब्धः सः वकारः कारणम् अस्ति यकारलोपे, यकारस्य लोपाय। तथा चेत् यकारस्य लोपः यदि जातः तर्हि वायवोः इति रूपं सिद्धं न भविष्यति। किं रूपं सिद्धं भविष्यति? वावोः इति रूपं। यकारः एव न स्थितः यदि, तर्हि रूपं वावोः इति सेत्स्यति। रूपं किमपेक्षितं? वायवोः इति रूपम् अपेक्षितं। तर्हि अस्य यकारलोपस्य निवृत्तिः तदैव सम्भवति यदि कृतः वकारादेशः स्थानिवत् स्यात्। एवं वा न वा? तर्हि आदेशः स्थानिवत् स्यात् इति आदौ स्थानिवदादेशो नल्विधौ इत्यनेन उच्यते, परन्तु तत्रैव उच्यते अनल्विधौ। अल्विधौ तु आदेशः स्थानिवन्न स्यात्। नाम अल्विधौ आदेशः स्थानिवन्न स्यात्। अत्र अल्विधिः अस्ति, अतः आदेशः स्थानिवन्न भवति इत्युच्यते। आदेशः स्थानिवन्न यदि स्यात् तर्हि लोपो व्योर्वलि इत्यनेन यकारस्य प्राप्तिः भवत्येव खलु। तर्हि किं कर्तव्यं? तर्हि अचः परस्मिन् पूर्वविधौ इत्यस्य सविधे गन्तव्यं। तत् किं कथयति? तत् कथयति परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। परनिमित्तः नाम ओस् इति प्रत्ययस्य यः ओकारः तम् ओ रूपम् अचं निमित्तीकृत्य अजादेशः। अजादेशः कः? नाम ऊ स्थाने व इति यः आदेशः, सः व इति आदेशः स्थानिवत् स्यात्। स्थानी कः वर्तते? ऊवत् स्यात्। नाम एषः व ऊवत् भवति। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन कः दृष्टः?
इति चेत् पूर्वत्वेन अत्र य इति दृष्टः। तस्य कः विधिः अत्र प्राप्यमाणः अस्ति अथवा कर्तव्यः वर्तते इति चेत् लोपविधिः। केन? लोपोव्योर्वलि इत्यनेन। परन्तु अयम् आदेशः स्थानिवद् यदि सम्पन्नः तर्हि तु लोपोव्योर्वलि इत्यस्य प्रवृत्तिरेव न भविष्यति खलु। अतः एव अल्विध्यर्थमपि स्थानिवद्भावः भवतु एतदर्थम् अचः परस्मिन् पूर्वविधौ इति अस्ति खलु। अतः एषः व इति वर्णः यदि स्थानिवत् सम्पन्नः तर्हि तु लोपोव्योर्वलि इत्यस्य कृते परतः वल् न लप्स्यते। परतः वल् यदि न लब्धः तर्हि तु अत्र लोपोव्योर्वलि इत्यस्य प्रवृत्तिः न भविष्यति। अतः अत्र रूपं वायवोः इत्येव भविष्यति। परन्तु समस्या काचित्। नपदान्त इति सूत्रम् अत्र यलोपविधौ कर्तव्ये उपस्थितं भवति। नाम अचः परस्मिन् पूर्वविधौ इति सूत्रस्य निषेधः अत्र नपदान्त इत्यनेन सूत्रेण क्रियमाणः वर्तते यलोपविधौ कर्तव्ये, यथा अस्माभिः गते उदाहरणे दृष्टं। तथा चेत् अचः परस्मिन् पूर्वविधौ इत्यस्य निषेधः यदि नपदान्त इत्यनेन सूत्रेण जातः यलोपविधौ कर्तव्ये, तर्हि तु परनिमित्तः अजादेशः अत्र स्थानिवत् न भविष्यति। नाम परनिमित्तः यः व इति अस्ति सः व स्थानिवत् नाम ऊवत् न भविष्यति। एवं खलु। अयं व ऊवत् यदि न भविष्यति, क्षन्तव्यः, अयं व यदि ऊवत् न भविष्यति तर्हि लोपोव्योर्वलि इत्यस्य प्रवृत्तिः भविष्यति एव। कुतः? वलपरकत्वं लप्स्यते। अतः तेन यकारलोपः भविष्यत्येव। तेन वावोः इति अनिष्टः प्रयोगः एव लप्स्यते। वायवोः इति प्रयोगः नैव लप्स्यते। अयं विषयः अत्र उच्यमानः अस्ति पङ्क्तौ पूर्वपक्षे। परन्तु तथा न शङ्कनीयम् इत्यपि उच्यमानं वर्तते। किमर्थं न शङ्कनीयम् अथवा तथा अत्र प्रवृत्तिः भवति इति न वक्तव्यं। किमर्थं न वक्तव्यम् इति चेत् तदर्थम् अग्रे उपायः उच्यमानः अस्ति। उपायस्तु चिन्तनीयः, उपायस्तु अग्रे वक्तव्यः, वक्ष्यते। परन्तु ततः पूर्वम् अत्र यः पक्षः आरब्धः खलु तस्य पक्षस्य अवगमनं सम्यक्तया कर्तव्यं। तच्च अस्माभिः एतावता विवरणेन ज्ञातं। स एव च पक्षः अत्र पङ्क्तौ उच्यमानः वर्तते। कथं? पश्यन्तु, पुनः पङ्क्तिं पठन्तु। यद्विवरणम् एतावता अस्माभिः कृतं तस्य विवरणस्य स्पष्टता भवति। किमुक्तं? न च वायवोः इत्यत्रापि लोपोव्योर्वलि इति यलोपे कर्तव्ये उकारादेशस्य वकारस्य स्थानिवत्वनिषेधः स्यादिति वाच्यम्। एतावतः पक्षस्य अथवा पूर्वपक्षस्य अस्माभिः समन्वयनं कृतं। नाम एवं न वक्तव्यं। तर्हि कुतः न वक्तव्यं? तत्तु अग्रे वक्ष्यते। नाम अस्माकं पुरतः इदानीं या समस्या उपस्थिता वर्तते, नाम अचः परस्मिन् पूर्वविधौ इति सूत्रस्य अत्र निषेधः जायमानः वर्तते। क्व? वायवो इत्यत्र। कुतः? यलोपविधौ तत्र नपदान्तद्विर्वचनवरे यलोप इत्यादिसूत्रस्य प्रवृत्तिः तत्र वर्तते। यथा अस्माभिः पूर्वं यातिः इति उदाहरणं साधितं तद्वद् अत्रापि। परन्तु नलोपः नपदान्तद्विर्वचनयलोप इत्यादिना सूत्रेण यदि अत्र नाम अस्मिन् उदाहरणे अपि यदि स्थानिवद् नाम परनिमित्तः अजादेशः स्थानिवन्न भवति इति यदि वक्ष्यते, नाम स्थानिवद्भावस्य निषेधः अत्र यदि करिष्यते तर्हि अत्र यलोपस्य निवृत्तिः भवितुं नार्हति। यलोपः भविष्यति एव। वावोः इत्येव अनिष्टः प्रयोगः लप्स्यते। तर्हि सः अनिष्टः प्रयोगः न लभ्येत। नाम अत्र
लक्ष्यं किम् अस्ति अस्माकम् अस्माभिः अत्र अचः परस्मिन् पूर्वविधौ इत्यस्य एव प्रवृत्तिः दर्शनीया अस्ति। नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वार इत्यस्य तु अत्र अप्रवृत्तिरेव दर्शनीया। परन्तु एतावता यावत् अस्माभिः पठितं, यावत् श्रुतं, यावत् ज्ञातं तदनुसारं तु एतावता अत्र अचः परस्मिन् पूर्वविधौ इत्यस्य सूत्रस्य निषेधः प्रवर्तनीयः एव। नाम नपदान्त इत्यस्य निषेधस्य अत्र प्रवृत्तिः स्यादेव, परन्तु सः निषेधः अत्र नापेक्षितः। एतदर्थम् अग्रे काचिद् युक्तिः अत्र उच्यते। युक्तिः वा प्रमाणं वा वचनं वा किञ्चन अत्र उच्यते। अतः तस्य वचनस्य अवगमनाय एतावता अस्माभिः यः पक्षः उपस्थापितः वर्तते अथवा पठितः वर्तते तस्य स्पष्टता अस्माकं बुद्धौ नूनमेव भवेत्। समीचीनं भवतु। तर्हि किं कथयति अग्रे तत् पश्यन्तु। कथयति आदौ उक्तवान् न च वाच्यम् इति महती पङ्क्तिया उक्ता। तदनन्तरं कथयति स्वरदीर्घयलोपेषु लोपः एव अजादेशः न स्थानिवदिति वार्तिके परिगणनात्। इदमेव समाधानम् अस्ति, परन्तु तत्तु समाधानं वक्ष्यते। नाम अस्यापि अर्थः ज्ञातव्यः, तदनन्तरमेव खलु समाधानमपि ज्ञातं भविष्यति। भाष्ये स्थानिवदादेशो नल्विधौ इत्यत्र वार्तिकं पठितं। किं वार्तिकं? वार्तिकम् एवं भवति। तद्वार्तिकं शृण्वन्तु। प्रतिषेधे स्वरदीर्घयलोपेषु लोपाजादेशो न स्थानिवत् इति वार्तिकं पठितं। तस्य वार्तिकस्य अर्थः कः नाम अर्थं शृण्वन्तु। नाम प्रतिषेधे, प्रतिषेधः नाम कः? निषेधः। निषेधो नाम कः? नपदान्तद्विर्वचन इत्यादि यः प्रतिषेधः सः प्रतिषेधः। प्रतिषेधे स्वरदीर्घयलोपेषु नाम स्वरे यः निषेधः उच्यमानः वर्तते स्थानिवद्भावस्य, स्वरविधौ यः निषेधः उच्यमानः वर्तते स्थानिवद्भावस्य, दीर्घविधौ च यः निषेधः उच्यमानः वर्तते स्थानिवद्भावस्य, अथवा यलोपे च यः प्रतिषेधः उच्यमानः वर्तते स्थानिवद्भावस्य, तेषु विधिषु नाम प्रतिषेधे स्वरः स्वरविधौ दीर्घविधौ यलोपविधौ च लोपरूपः आदेशः लोपरूपः अजादेशः स्थानिवद् न भवति इति वक्तव्यम्। नाम एषु विधिषु केषु विधिषु स्वरविधिषु स्वरविधौ दीर्घविधौ यलोपविधौ अथवा स्वरदीर्घयलोपेषु एतेषु तत्र स्थानिवद्भावस्य निषेधः कदा न मन्तव्यः? यदा अजादेशः लोपरूपः एव भवति, न तु अन्यरूपः। प्रकृते अस्माकम् अजादेशः किं रूपः वर्तते? वायवोः इत्यत्र वरूपः वर्तते। व इति आदेशः लब्धः वर्तते। नाम वायु ओस् इत्यत्र उ इत्यस्य तत्र व इति आदेशः जातः अस्ति, न तु लोपरूपः आदेशः कृतः अस्ति इति स्मरन्तु। नाम वायु ओस् इत्यत्र उ स्थाने यण् कृतः खलु, इको यण् चित्तेन, तेन यण् वकारः कृतः अस्ति, लोपः न कृतः वर्तते। लोपरूपः आदेशः अत्र नास्ति। वार्तिकं तु किं कथयति? नाम यलोपविधौ स्थानिवद्भावः तदा एव वक्तव्यः यदि तत्र यः आदेशः वर्तते सः आदेशः लोपरूपः वर्तते। अन्यथा न। यथा अस्माभिः गत उदाहरणे दृष्टमेव याति इत्यत्र तत्र अकारस्य लोपः क्रियते, अतः स्थानिवद्भावस्य तत्र निषेधः क्रियते। अतः यलोपविधौ स्थानिवद्भावस्य निषेधः तदा एव यदि आदेशः लोपरूपः वर्तते। अत्र तु आदेशः लोपरूपः नास्ति, अत्र तु आदेशः व इति रूपः वर्तते।
इति अर्थः वर्तते। कस्य वार्तिकस्य? प्रतिषेधे स्वरदीर्घयलोपेषु लोपाजादेशो न स्थानिवत् इत्यस्य सूत्रस्य। अधुना पुनः आगत्य तां पङ्क्तिं पश्यन्तु, नाम समाधानपरां पङ्क्तिं पश्यन्तु। किमुक्तं? स्वरदीर्घयलोपेषु, नाम अत्र अस्माकं यलोपविधिः विषये चर्चा जायमाना वर्तते। स्वरदीर्घयलोपेषु लोपः एव अजादेशः, नाम लोपः एव यः अजादेशः वर्तते सः न स्थानिवदिति वार्तिके परिगणनात्। तच्च वार्तिकं भाष्यस्थं मया अधुना उक्तमेव। कथयति, इह च वकारस्य लोपरूपत्वाभावात्, नाम वायवोः इत्यत्र यकारस्य स्थाने यः, नाम उकारस्य स्थाने यः क्षन्तव्यः, वायु ओस् इत्यवस्थायाम् उकारस्य स्थाने यः वकारः जातः सः न लोपः, सः लोपादेशः न, सः तु वकारादेशः अस्ति। अतः लोपादेशे सत्येव तत्र स्थानिवद्भावस्य निषेधः न पदान्त इत्यनेन सूत्रेण वक्तव्यः, यथा अस्माभिः याति इति गतसूत्रे दृष्टमेव। अधुना तदेव अत्र तु लोपादेशः नास्ति, वकारादेशः अस्ति इति कृत्वा अचः परस्मिन् पूर्वविधौ इत्यस्य निषेधः न पदान्त द्विर्वचनवरे यलोप इति वायवोः इत्यत्र न प्रवर्तते। याति इत्यादिषु तु प्रवर्तते, परन्तु वायवोः इत्यत्र न प्रवर्तते इति तत्र स्पष्टता काचित् कृता अस्माकं कृते व्याख्यात्रा। यद्यपि उद्ग्रन्थस्थः अयं विषयः, नाम महाभाष्यस्थः अयं विषयः, तथापि प्रसङ्गानुरोधेन अत्र चर्चितः। अस्तु इति तत्र यलोपविधौ परनिमित्तः अजादेशः स्थानिवन्न भवति इति एतस्य उदाहरणम् अस्माभिः दृष्टम्। सूत्रे अग्रिमः विधिः भवति स्वरविधिः। पदान्तविधेः उदाहरणं दृष्टं, द्विर्वचनविधौ निषेधः दृष्टः, वरे परतः वरच प्रत्यये परतः निषेधः दृष्टः। निषेधो नाम कस्य? स्थानिवद्भावस्य। परनिमित्तः अजादेशः स्थानिवन्न भवति इति यलोपविधिविषये चर्चा कृता। इदानीं स्वरविधिविषये अस्ति चर्चा कर्तव्या। तत्र कथयति, स्वरविधौ यथा चिकीर्षकः इति। तत्र सामान्येन चिकीर्षकः इत्यस्य रूपस्य सिद्धिः अस्ति कर्तव्या। तद् व्याख्यात्रा अत्र दर्श्यमाना एव अस्ति। किं कथयति? चिकीर्ष इति सन्नन्तात् णुल्। यद्यपि चिकीर्ष इत्यस्य रूपसिद्धिस्तु अस्माभिः अग्रे एव करिष्यते। तत्र कृ धातोः, कृ इति डुक्रियकरणे इति धातोः, नाम तस्य कृ इति अवशिष्यते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन सूत्रेण सन् प्रत्ययः भवति। सनि परतः धातोः द्वित्वं भवति। तत्र या प्रक्रिया अस्ति तां प्रक्रियां वयं सन्नन्तप्रकरणे विस्तरेण पठिष्यामः। एवं खलु? सन्नन्तः अत्र धातुः भवति कः? चिकीर्ष इति। तत्र चिकीर्ष इति धातोः, नाम सन्नन्तात् धातोः णुल् प्रत्ययः क्रियते। णुल् त्रिचौ इत्यनेन समीचीनं। चिकीर्ष इत्यत्र षकारः यः श्रूयते खलु, सः वस्तुतः सन्, नाम ष इति यः भागः सः सन्, तस्य षत्वं भवति। धातोः कर्मणां समानकर्तृकादिच्छायां वा इत्यनेन तत्र तदेव लाघवेन प्रक्रियां कथयामि चेत् सन् प्रत्ययः भवति। तत्र ऋत् इद्धातोः इत्यनेन धातोः तत्र आदौ दीर्घादिकं भवति। अज्झनगमां सनिचित्यनेन दीर्घः भवति। ऋत् इद्धातोः इत्यनेन तत्र इकारादेशः भवति, स च रपरसन् भवति। किर् इति सम्पद्यते। किर् इत्यस्य द्वित्वं क्रियते सन्यङोः इत्यनेन। किर्किरस, तदनन्तरं हलादिशेषः किकिरसः, कुहोश्चोः इत्यनेन चुत्वं भवति चीकिरसः। चीकिरस, चिकीर्स, तदनन्तरं षत्वं भवति।
हलिच इत्यनेन दीर्घः भवति चिकीर्ष, चिकीर्ष इति लभ्यते। अतीव लाघवेन सा प्रक्रिया अत्र उक्ता, विस्तरेण तु उक्तमेव सन्नन्तप्रक्रियायां वयं पठिष्यामः। मध्ये यदि कस्मिंश्चित् प्रकरणे प्रसङ्गानुरोधेन अपेक्षा यदि भविष्यति तर्हि वयं चिकीर्ष इत्यस्य अथवा एतादृशस्य कस्यचित् प्रयोगस्य रूपसिद्धिम् अग्रे करिष्यामः। अन्यथा सन्नन्तप्रक्रियायां तु विस्तरेण तत् सन्नन्तप्रकरणमेव एकं वर्तते, तत्र तु विस्तरेण चर्चा करिष्यते एव। भवतु तर्हि चिकीर्ष इति मूलधातुः अत्र कृ इति धातुः आसीत्, परन्तु सनाद्यन्तानामपि धातुसंज्ञा भवति इति वयं श्रुतवन्तः स्याम एव। न श्रुतवन्तः स्याम यदि तर्हि सनाद्यन्ता धातवः इति सूत्रम् अग्रे पठिष्यते। तेन सूत्रेण चिकीर्ष इत्यस्य धातुसंज्ञा विधीयते। तर्हि चिकीर्ष इति धातोः कर्तरि णुल् प्रत्ययः भवति, णुल् कृत् प्रत्ययः वर्तते। अतः कृत् प्रत्ययाः धातोः एव विहिताः इति कृत्वा चिकीर्ष इति धातोः णुल् प्रत्ययः कथयति अग्रे णुल्केन सूत्रेण णुल् त्रिचौ इत्यनेन। ततः तस्य अकादेशः केन इत्युक्ते युवोरनाकौ इति सूत्रं श्रुतं स्यात् भवद्भिः अथवा अग्रे पठिष्यते। युवोरनाकौ इत्यनेन सूत्रेण अकादेशः भवति। का स्थितिः? चिकीर्ष अका इति स्थितिः भवति। तदनन्तरं कथयति सनः अकारस्य अतोलोपः, सूत्रमेव अतोलोपः इत्यनेन चिकीर्ष इत्यत्र यः सन् वर्तते, नाम यस्य षकारेण षकारः लब्धः, षत्वेन षकारः लब्धः वर्तते, तस्य अकारस्य लोपः भवति। अतः चिकीर्ष अक मेलनेन चिकीर्षक, ततः सुप्रत्ययः सस्यऋत्वे विसर्गे सति चिकीर्षकः इति रूपं सिद्धं भवति। एवं खलु? तत्र कथयति अत्र ईकारस्य लितीत्युदात्तत्वे कर्तव्ये अल्लोपः न स्थानिवत् इत्युच्यते। आदौ तु अत्र लिति इति सूत्रेण किं कार्यं क्रियते तदेव वयं पश्यामः। तदनन्तरम् अत्र स्थानिवद्भावस्य प्राप्तस्य निषेधस्य किं प्रयोजनम्, अथवा स्थानिवद्भावः कथं प्राप्तः भवति, क्व प्राप्तः भवति, अपि च निषेधः किमर्थः, तत्सर्वं पश्चात् द्रक्ष्यामः। तदर्थम् अत्र लिति इति यत् सूत्रं वर्तते तस्य अर्थः ज्ञातव्यः। स्वरप्रकरणे षष्ठाध्यायस्य प्रथमः पादः स्वरविधायकः, नाम स्वरव्यवस्थाविधायकः। स्वरव्यवस्था तत्र वैदिकस्वरव्यवस्था तत्र उक्ता वर्तते। तत्र लिति इति सूत्रेण उच्यते लितिप्रत्ययात् पूर्वं, नाम लित् प्रत्ययः यदा परतः भवति ततः पूर्वम् उदात्तं भवति। उदात्तञ्च वयं जानीमः, उच्चैरुदात्तः इति उदात्तस्वरविधानं भवति। तत्र लित् प्रत्ययः परतः कः वर्तते? अक। कुतः? यतः सः कस्य स्थाने विहितः वर्तते? सः णुलः स्थाने विहितः वर्तते। णुल् पश्यन्तु, णुलि लकारस्य इतसंज्ञां कुर्मः, णकारस्यापि इतसंज्ञां कुर्मः, कः अवशिष्यते? वु इति अवशिष्यते। अतः स्थानिवद्भावेन तत्रापि अकादेशे अपि लिद्धर्मः प्रविशति एव। अतः अक् इति लित् वर्तते। अतः अकपरतः, नाम चिकीर्षकः इत्यत्र अक इति परतः अस्ति एव। अतः ततः पूर्वं चिकीर्ष इत्यत्र यः ईकारः वर्तते खलु, तस्य उदात्तत्वं भवति, तस्य उदात्तस्वरत्वं भवति। अतः चिकीर्षक इत्यत्र लिति इत्यस्य सूत्रस्य इदं प्रयोजनं। समीचीनम्। इतः परम् अस्यां पङ्क्तौ किम् उक्तं तत् पश्यामः। तत्र उच्यते अत्र ईकारस्य लिति इति उदात्तत्वे कर्तव्ये अल्लोपो न स्थानिवत् इति। नाम अस्माभिः
तत्र यः चिकीर्ष इत्यस्य अन्त्यः अकारः लोपितः खलु, तस्य लोपः कृतः खलु, सः लोपः अत्र स्वरविधौ कर्तव्ये स्थानिवत् न भवति। स्थानिवद्भावः केन प्राप्तः तत्र इति चेत् अचः परस्मिन् पूर्वविधौ इत्यनेन प्राप्तः वा न वा। परनिमित्तः अजादेशः अत्र तदेव आर्धधातुकं णुल् आर्धधातुकसंज्ञकं णुल् इति प्रत्ययं निमित्तीकृत्य अतोलोपः इत्यनेन सूत्रेण प्रवृत्तः यः अजादेशः, नाम अचः स्थाने विहितः यः आदेशः, कः आदेशः? लोपादेशः। स्थानिवत् स्यात् नाम अवत् स्यात्। कदा? पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। अत्र पूर्वत्वेन तत्र चिकी इति ककारोत्तरवर्तीयः ईकारः वर्तते, तस्य उदात्तत्वं कर्तव्यं वर्तते, एवं खलु। परन्तु सः ईकारः उदात्तः तदैव भविष्यति यदि अत्र लोपादेशः स्थानिवत् न स्यात्। लोपादेशः स्थानिवद् भावं न प्राप्नुयात्, नाम लोपः अ, आदेशः कः? लोपः, स्थानी कः? अ, अकारधर्मं न प्राप्नुयात्। यदि एषः लोपः अकारधर्मं प्राप्नुयात् तर्हि अत्र मध्ये अकारव्यवधानकारणात् अक इति यः लित् वर्तते, णुलः अकादेशः कृतः, अतः सोऽपि लित् वर्तते। अक इति यः लित् प्रत्ययः परतः वर्तते, तस्य अपि च ईकारस्य मध्ये एतेन अकारेण व्यवधानं करिष्यते यदि स्थानिवद्भावः अत्र जातः। अतः उच्यते न पदान्तद्विर्वचनवरेयलोपस्वर, अर्थात् स्वरविधौ कर्तव्ये परनिमित्तः अजादेशः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये तत्र स्थानिवत् न भवति इति। परनिमित्तः अजादेशः न स्थानिवत् इति उक्तमेव। अतः अत्र योऽयं लोपः सः लोपः अवत् न भवति। अवत् न भवति इति कृत्वा अस्मात् लित् प्रत्ययात् पूर्वं तत्र यः चिकीर्ष इत्यस्य ईकारः वर्तते तस्य उदात्तत्वं भवति, एवं खलु। इदानीम् अत्र भवन्तः पश्यन्ति अथवा चिन्तयन्ति, समग्रापि प्रक्रिया यदि भवतां पुरतः वर्तते, मस्तिष्के वा अथवा टिप्पणीपुस्तिकायां, तर्हि अत्र भवन्तः पश्यन्ति यत् यः लित् प्रत्ययः अस्ति परतः तत्र अकारेण व्यवधानं न भवतु इति कृत्वा यः लोपः विहितः सः लोपः स्थानिवत् न भवतु इति उक्तं न पदान्त इत्यनेन सूत्रेण। परन्तु तदनन्तरमपि मध्ये, नाम एषः ईकारः यः उदात्तः कर्तव्यः वर्तते तस्य अपि च लित् यः वर्तते अक इति प्रत्ययः तस्य च मध्ये रेफस्य षकारस्य च व्यवधानम् अस्ति एव खलु, वा न वा। चिकी तदनन्तरं किमस्ति? र ष, चिकीर्ष इति रेफषकारयोः व्यवधानम् अस्ति एव खलु। अतः अकारस्य स्थानिवद्भावनिषेधे सति अपि साक्षात् लित् प्रत्ययात् पूर्वं यस्य उदात्तत्वविधानं कर्तव्यं वर्तते ककारोत्तरवर्तिनः ईकारस्य, तस्य पुनरपि मध्ये अव्यवहितत्वं नास्ति, व्यवहितत्वमेव अस्ति। नाम रेफषकाराभ्यां तत्र व्यवधानं कृतमेव अस्ति। अतः कथं पुनरपि एषः ईकारः तत्र उदात्तसंज्ञकः स्यात्? तत्र उच्यते अग्रे किमुच्यते पश्यन्तु। यद्यपि ईकारः नाम ककारोत्तरवर्ती यः ईकारः वर्तते सः
अल्लोपस्थानीभूतात् अकारात् अव्यवहित अकारात् न अव्यवहितपूर्वः। नाम अल्लोपस्थानीभूतात् अकारात् नाम अल्लोपस्य नाम अकारस्य लोपः यः वर्तते, लोपादेशः यः वर्तते, तस्य स्थानीभूतः यः वर्तते अकारः, तस्मात् न अव्यवहितपूर्वः नाम मध्ये रेफषकाराभ्यां तत्र व्यवधानं कृतं वर्तते इत्यर्थः। न अव्यवहितपूर्वः इति स्थानिवद्भावस्य प्राप्तिरिह नास्ति, खलु? नाम स्थानिवद्भावस्य अत्र प्राप्तिरेव नास्ति, केन? अचः परस्मिन् पूर्वविधौ इत्यनेन, खलु? यतः पूर्वत्वेन दृष्टस्य तत्र विधिः न जायमानः वर्तते। स्थानीभूतः यः अकारः वर्तते तत्र यस्य स्थाने अजादेशः कृतः वर्तते, ततः प्राक्तनः कः वर्तते? ष इति वर्तते। ततः पूर्वं कः वर्तते? र इति वर्तते। ततः पूर्वं कः वर्तते? इ इति वर्तते। अतः ष इत्यस्य तु विधिः न खलु क्रियमाणः वर्तते। विधिस्तु ततः अपि पूर्वं यः रेफः, ततः अपि पूर्वं यः ईकारः, तस्य तत्र उदात्तविधिः क्रियमाणः वर्तते। अतः कथमत्र स्थानीवद्भावस्य प्राप्तिः? यदि च अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानीवद्भावस्य प्राप्तिरेव नास्ति अत्र, तर्हि तस्य निषेधेन अपि किं प्रयोजनं? तद् सः पक्षः अत्र उत्थापितः, नाम यद्यपि इति कृत्वा, नाम यद्यपि एवम् अस्ति तथापि उच्यते, समाधानम् उच्यते, अस्मादेव ज्ञापकात्। कस्मात् ज्ञापकात्? नाम स्वरविधौ परनिमित्तः अजादेशः स्थानिवत् न भवति इति यः निषेधः आरब्धः, अयं निषेधः एव ज्ञापकः भवति। अस्मादेव ज्ञापकात् पूर्वसूत्रे नाम अचः परस्मिन् पूर्वविधौ इत्यस्मिन् सूत्रे पूर्वत्वं व्यवहित अव्यवहितसाधारणं, नाम पूर्वत्वं तत्र अव्यवहितमपि परिगणयिष्यते, व्यवहितम् अपि परिगणयिष्यते इति। अतः प्रकृते अव्यवहितस्यापि ईकारस्य तत्र उदात्तविधिः प्राप्तः भवत्येव। अतः तस्मिन् विधौ स च स्वरविधिः, तस्मिन् स्वरविधौ कर्तव्ये परनिमित्तः अजादेशः, नाम अत्र परनिमित्तः अजादेशः कः? लोपादेशः, सः स्थानेवत् न भवति इत्युच्यते। एवं खलु? तस्य अन्यदपि प्रयोजनं यदस्ति तत् पूर्वम् उक्तमेव इति तदर्थं कथयति। तत्प्रयोजनं तु पूर्वसूत्रे एव उक्तम् इति, नाम तस्य प्रयोजनं तु अस्माभिः पूर्वसूत्रे एव उक्तं। पूर्वसूत्रे किम् उक्तं यदि तं विचारम् अधुना भवन्तः पुनः गत्वा पठन्ति तर्हि पूर्णतया स्पष्टता भवति। पश्यन्तु, तत्र स्थानीभूतादचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्य इति एतदनन्तरं किम् उक्तवान् आसीत्? अत्र स्थानिनि सति यद्भवति तदादेशेऽपि भवति, यन्न भवति तदादेशेऽपि न भवति इत्येवम् अशास्त्रीयस्यापि कार्यभावस्य अतिदेशः भवति। तत्राद्ये वव्रश्च इति उदाहृतमेव, तत्र न सम्प्रसारणे सम्प्रसारणमिति निषेधकार्यस्य शास्त्रीयत्वात्। द्वितीये तु गणयति इति उदाहृतं, तत्र गणयति इत्यस्य विषये अन्ते पश्यन्तु, उपान्तिमपङ्क्तिं पश्यन्तु, न चात्र इत्यतः किं कथितवान् पश्यन्तु। न चात्र गकारात् अकारस्य स्थान्यकारान्न पूर्वत्वं कुतः? णकारेण व्यवधानादिति वाच्यं। कुतः? तत्र समाधानम् उक्तं किं? पूर्वत्वं ह्यत्र व्यवहिता अव्यवहितसाधारणम् उत्तरसूत्रे स्वरे निषेधः लिङ्गात् इति। नाम स्वरविधौ यः निषेधः उत्तरसूत्रे उक्तः वर्तते चिकीर्षकः इत्यादौ, तन्निषेधादिदं ज्ञायते। नाम तत्र चिकीर्ष इत्यादौ स्वरविधिः यः वर्तते सः लिति इत्यादिषु परेषु साक्षात् तत्र अव्यवहितपूर्वः न लभ्यते। अतः
तेन ज्ञायते नाम स्वरविधौ स्थानिवद्भावनिषेधसामर्थ्यात् ज्ञायते यत् अचः परस्मिन् पूर्वविधौ इत्यत्र तत्र नाम पूर्वत्वं यद् वर्तते तद् अव्यवहितम् अथवा व्यवहितम् इति व्यवहिताव्यवहितसाधारणं वर्तते नाम व्यवहितत्वे अपि पूर्वत्वं स्वीक्रियते अव्यवहितत्वे अपि पूर्वत्वं स्वीक्रियते इत्यर्थः तत्र उक्तमासीत् तच्च तत्रैव स्पष्टीभविष्यति इत्यलम् तच्च अधुना अस्माभिः स्पष्टीकृतमेव अत्र अतः पौर्वापर्यसम्बन्धम् अपि अत्र तत्र बोधयन्नस्ति अस्माकं कृते व्याख्याता मन्ये तर्हि अचः परस्मिन् इत्यत्र गणयति इत्यादौ यः विचारः अस्माभिः कृतः तस्य विचारस्य स्पष्टता अत्र कृतेन विचारेण जाता स्यात् इति भवतु एवञ्च स्वरविधौ परनिमित्तः अजादेशः स्थानिवत् न भवति इत्येतस्य अपि अस्माभिः उदाहरणं दृष्टम् इदानीं वयम् अग्रे गच्छामः अग्रे कः विधिः वर्तते सूत्रे इति चेत् सवर्णविधिः न पदान्तद्विर्वचनवरे यलोपस्वरसवर्ण इति सवर्णविधिः वर्तते तत्र उदाहरणमुच्यते किमुच्यते किं कथयन्नस्ति व्याख्याता इति चेत् कथयति सवर्णविधौ यथा शिण्ठि इति साधनीयम् अस्ति अस्माभिः उदाहरणं शिण्ढि इत्यस्य रूपसिद्धिः आदौ सम्यक् द्रष्टव्या अस्ति ततः परमेव सवर्णविधौ परनिमित्तः अजादेशः स्थानिवत् न भवति इत्यस्य विषयस्य भविष्यति स्पष्टता तत्र शिण्ढि इत्यत्र व्याख्याता कथयति तस्य रूपसिद्धिं व्याख्याता एव कथयन्नस्ति शिष इति धातुः भवति शिष्लृविशेषणे इति धातुः रुधादिगणे पठिष्यते तदेव कथयन्नस्ति शिष इति धातोः रौधादिका लोट् धातो इत्यत्र तदेव षष्ठी पञ्चमी एकवचने धातोस् नाम ङस् प्रत्ययः ङसि इति प्रत्ययः भवति तस्य अस् अवशिष्यते अत्रापि सन्धिकार्यमस्ति स इत्यस्य रु भवति धातोरु रौधादिक् रु इत्यस्य र अवशिष्यते धातोररौधादिक् रोरि इत्यनेन रेफलोपः भवति धातो रौधादिक् ढ्रलोपे पूर्वस्य दीर्घोण इत्यनेन पूर्वमेव दीर्घः वर्तते ओकारः तथापि पर्जन्यवल्लक्षणप्रवृत्त्या सः ओकारः एव तत्र प्राप्तः भवति पर्जन्यवल्लक्षणप्रवृत्तिः का अस्ति तां वयम् अग्रे कदाचित् व्याख्यास्यामः अधुना न अस्तु धातोः अग्रे प्रक्रियां शिण्ढि इति प्रयोगं साधयामः टिप्पणीपुस्तिकायां वा अथवा तत्र मनःपटले वा अस्तु शिष लोट् एवं किल रौधादिकः एषः गणः अर्थात् रुधादिगणे पठितः एषः गणः लोटः ल अवशिष्यते शिष ल लस्य तत्र सिप् इति लादेशः भवति केन तिप्तस्थि सिप्तस्थ मिब्बस्मस् इत्यादिना सूत्रेण तदुच्यते किं मध्यमपुरुष एकवचनं सिप् नाम मध्यम शिषधातोः अपि लोटलकारे मध्यमपुरुषे एकवचने लोटः स्थाने सिप् इति आदेशः भवति इत्यर्थः का स्थितिः तत्र शिष सि शिष इत्यत्र प्रथमः षकारः तालव्यः भवन्तः पश्यन्तः एव सन्ति अन्त्यः तु मूर्धन्यः षकारः एवं किल शिष सि कथयति श्नम् अर्थात्
रुधादिगणे यः विकरणप्रत्ययः सः अत्र विधीयते। कः? रुधादिभ्यः श्नम् इत्यनेन श्नम् इति विकरणप्रत्ययः भवति। एवं खलु। श्नमः मकारस्य इतसंज्ञा भवति, अतः सः मित् अस्ति। शकारस्यापि इतसंज्ञा भवति, अतः सः शित् अपि अस्ति। मित् अस्ति इति कृत्वा मिदचोन्त्यात् परः इति परिभाषया सः यस्य उक्तः, कस्य उक्तः? रुधादिगणपठितस्य धातोः उक्तः। अतः तस्य धातोः यः अन्त्यः स्वरः वर्तते तस्मात् परः तस्यैव अन्तावयवः सन् एषः श्नम् तिष्ठति। श्नमः नकारः अकारश्च अवशिष्यते न इति, नाम अकारसहितः नकारः अवशिष्यते। अतः अत्र शि न ष सि, तदेव या स्थितिः लब्धा तां स्थितिम् अग्रे लिखितवान्। किं? शिनष सि। शिनष सि इत्यवस्थायाम् एकं सूत्रमग्रे पठिष्यते। तत्र सेह्र्यपिच्च इत्यनेन सूत्रेण सि स्थाने हि क्रियते। शिनष हि। शिनष हि इत्यवस्थायाम् एकं सूत्रमग्रे पठिष्यते। तेन हि स्थाने धि क्रियते। तत्सूत्रं हुझल्भ्यो हेर्थिः इति। अतः सेह्र्यपिच्च इत्यनेन यद् हि आदेशः कृतः सि स्थाने, तस्य कृते कथयति हित्वं व्याख्यातः, नाम हि भावः, नाम हि इति आदेशः। हि स्थाने यः धि इति विहितः तस्य कृते कथयति धित्वम्, अर्थात् हुझल्भ्यो हेर्थिः इति सूत्रम्। एवं किल? का स्थितिः लब्धा? शि न ष धि इति स्थितिः लब्धा। शि न ष धि इत्यवस्थायां झलां झष् झषि इत्यनेन सूत्रेण तत्र जष्ट्वेन तत्र षकारस्य स्थाने डकारः भवति। शिनड् धि इति स्थितिः लभ्यते। का स्थितिः? शिनड् धि। व्याख्यात्र पूर्वं किमुक्तं? ष्टुत्वम् इत्युक्तम्। एवं खलु? नाम ष्टुनाष्टुः इत्यनेन तत्र धि, नाम धि इति अस्ति खलु, तस्य धकारस्य स्थाने ढकारः भवति। एवं खलु? तच्च तदेव स्तोः ष्टुना ष्टुः, नाम ष्टुनाष्टुः इत्यनेन एव भवति। अतः पूर्वम् अस्माभिः अत्र तदनन्तरं किं कथयति एषः? सत्यं, ष्टुत्वं पूर्वं भवितुम् अर्हति। नाम अस्यामेव अवस्थायां ष्टुत्वं भवितुम् अर्हति। कस्याम् अवस्थायां? शि न ष धि इत्यवस्थायां। धि इति स्तुः वर्तते, अर्थात् तवर्गे अन्तर्भवति। षकारः यः वर्तते सः ष्टुना तत् नाम ष्टौ अन्तर्भवति, नाम सः ष्टुः अस्ति एव। अतः ष्टुना योगे स्तोः ष्टुत्वं, नाम शिनष इति मूर्धन्य षकारयोगे यः ष्टुः वर्तते, स्तोः अर्थात् धकारस्य ष्टुत्वं भवति। नाम धि इत्यस्य स्थाने तत्र ढकारः आगच्छति, धकारस्य ढकारः आगच्छति। अतः शिनष ढि। तदनन्तरं व्याख्याता कथयति तत्र शस्य जष्तुं डकारः, नाम शस्य जष्तुं भवति झलां झष् झषि इत्यनेन। तदनन्तरं तस्य डकारः लभ्यते। अतः शिनड् धि इति स्थितिः लभ्यते। क्षन्तव्यः, ष्टुत्वं तु पूर्वं कृतमेव अस्ति। शिनड् ढि इति स्थितिः लभ्यते। समीचीनं। शिनड् ढि इत्यवस्थायां तत्र श्नसोरल्लोपः चर्चितपूर्वः अस्ति। सूत्रं चर्चितपूर्वम् अस्ति अस्माकं गत उदाहरणेषु। कानि सन्ति कौस्तः इत्यत्र। तेन श्नस्य, नाम श्नं यः मध्ये अत्र विहितः वर्तते, कः? न रूपेण यः श्रूयमाणः वर्तते, तदुत्तरवर्ती यः अकारः अस्ति तस्य लोपः क्रियते। समीचीनं। का स्थितिः जायते? शि
न नाम अकारः तु तत्रत्यः लुप्तः, शि न ड ढि एवं खलु। तदनन्तरम् एषः यः नकारः वर्तते तस्य नकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः भवति। नस्य मस्य चापदान्तस्य झलि अनुस्वारः इति उच्यते तेन। का स्थितिः जाता? शिं नाम नकारः, नकारस्य किं जातम्? अनुस्वारः जातः खलु। शिं ड ढि अथवा शि अनुस्वारः ड ढि अथवा शिं न क्षन्तव्य शिं ड ढि समीचीनं। तदनन्तरम् अनुस्वारस्य यै परस्सवर्णः इत्यनेन सूत्रेण अनुस्वारस्य यै इति तस्य परसवर्णः नकारः सूत्रमग्रे पठिष्यते। यः अनुस्वारः अस्ति तस्मात् परः कः वर्तते? अधुना डकारः वर्तते। तस्य सवर्णीयः वर्तते णकारः अनुनासिकः। स एव णकारः अस्य अनुस्वारस्य स्थाने अपि आगच्छति। किं रूपं भवति? षीणडढि षण्ढि इति रूपं। षण्ढि इति रूपं भवति। अत्र झरोझरि सवर्णे इत्यनेन सूत्रेण विकल्पेन डकारस्य लोपः अपि भवति। अतः षिण्ढि इति ढकारयुक्तं रूपमपि लभ्यते। षेण्ढि इति डकार युक्तं रूपमपि लभ्यते। नाम डकारोऽपि भवति मध्ये, ढकारः अपि भवति। अतः षेण्ढि इत्यपि अस्ति प्रयोगः, षिण्ढि इत्यपि प्रयोगः वर्तते। समीचीनम्। इति तु अस्माभिः रूपसिद्धिः कृता। इदानीम् अस्यां रूपसिद्धौ अस्माकं कः विचारः तद्द्रष्टव्यम्। आदौ अस्माभिः कस्य लोपः कृतः, नाम आदेशः कस्य कः आदेशः कृतः इति द्रष्टव्यम्। अत्र यद्यपि बहुविध आदेशाः अस्माभिः कृताः, परन्तु अस्माकं विचारः यत्र कर्तव्यः अस्ति अस्माभिः, तत् स्थलं किं भवति इति चेत् तत् स्थलं भवति श्नमः नकारस्य नकारोत्तरवर्ती यः अकारः तस्य लोपः। तस्य च लोपः केन कृतः इति चेत् श्नसोरल्लोपः इत्यनेन कृतः। तर्हि नकारोत्तरवर्ती यः अकारः तत्र अस्ति सः वर्तते स्थानी। कः वर्तते? स्थानी। आदेशः कः वर्तते? लोपः। अतः सर्वादौ आरम्भे स्थानिवदादेशो नल्विधौ इत्यतः आगच्छन्तु। आदेशः स्थानिवत् स्यात् नाम लोपः स्थानिवत् स्यात् नाम अवत् स्यात्। परन्तु यदि तथा स्यात् तर्हि अस्य नकारस्य अनुसारः भविष्यति वा? केन? अनुसारस्य यै परसवर्णः इत्यनेन न। कुतः? यतः अग्रे तु अकारः तर्हि उपस्थितः भविष्यति स्थानिवद्भावेन। तर्हि तु यै प्रत्याहारस्थः वर्णः परतः ड इति न लप्स्यते। कथम् अनुस्वारः स्यात्? तर्हि तत्रैव सूत्रे उक्तम् अनल्विधौ नाम अल्विधौ स्थानिवद्भावो न। अतः अत्र अल्विधिः अस्ति इति कृत्वा स्थानिवद्भावः अत्र न भवति। समीचीनं। परन्तु अत्र उपस्थितं तर्हि अचः परस्मिन् पूर्वविधौ तत् कथयति। परनिमित्तः अजादेशः। परनिमित्तः कः अजादेशः इति चेत् तदेव श्नसोरल्लोपः इत्यस्य कृते अपि परतः आर्धधातुकसंज्ञकः अपेक्षितः खलु इत्येव किल। इदमेव निमित्तमासीत् खलु, स्मरामि अहम् एकक्षणं पुनरपि पश्यामः। श्नसोरल्लोपः सत्यं नैव सार्वधातुकङ्गितपरकत्वम् अपेक्षितं। समीचीनं। तच्च परतः तस्य ङित्वं वर्तते एव। यतः तस्य अपिद्धर्मारोपः क्रियते सेर्यपिच्च इत्यनेन। अपित् सार्वधातुकं ङित्वद् भवति इति सार्वधातुकमपित् इत्यनेन उच्यते। तानि सर्वाणि रहस्यानि अग्रे स्फुटानि भविष्यन्ति। सद्यः भवन्तः अत्र चिन्तयन्तु यत् अत्र स्थानिवद्भावेन अकारः यदि आगतः कस्मिन् आदेशे
तर्हि अनुस्वारो न भविष्यति। अस्तु, वयं कुत्र स्मः? अचः परस्मिन् पूर्वविधौ इत्यनेन वयम् इदानीं स्थानिवद्भावं प्रापयन्तः स्मः। कथं? तस्य प्रवृत्तिः कथम् इति चेत् सूत्रार्थं स्मरन्तु। परनिमित्तः अजादेशः नाम ढि इति इत्येतन्निमित्तीकृत्य आगतः यः अजादेशः। कः अजादेशः? अचः स्थाने आदेशः। कः सः अच् इति चेत् श्नमः न इति यः अस्ति तस्य नकारोत्तरवर्तीयः अकारः, तस्य स्थाने आदेशः। कः आदेशः? अ इति आदेशः स्थानिवत् स्यात्। नाम अवत् स्यात्, पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। तत्र पूर्वं कः वर्तते इति चेत् तद् अनुस्वारः। अनुस्वारः तत्र कर्तव्यः वर्तते। पूर्वत्वेन दृष्टस्य विधौ कर्तव्यः, नाम अनुस्वारस्य तत्र परसवर्णविधिः खलु कर्तव्यः, षेण्ढि इति। अतः तादृशविधौ कर्तव्ये। इदानीं परनिमित्तः अजादेशः अत्र स्थानिवद् जातः। समीचीनम्। परनिमित्तः अजादेशः अत्र स्थानिवद् जातः यदि, तर्हि पुनरपि अत्र इदानीम् अकारव्यवधानेन अनुस्वारस्य परसवर्णत्वं न भविष्यति इति। परसवर्णत्वं किम्? अत्र ततः पूर्वम् अनुस्वारः एव न भविष्यति। कुतः? अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णत्वमेव न भविष्यति। एवं खलु? परसवर्णत्वं नास्ति यदि तर्हि नाम नकारस्य आदौ अनुस्वारः एव न भविष्यति। केन? नश्चापदान्तस्य झलि इत्यनेन। कुतः? यतः अकारः तु झल् प्रत्याहारे नास्ति। अतः झलपरगत्वाभावात् परसवर्णत्वमेव यदि न स्यात् तर्हि तस्य अनुस्वारोऽपि कथम् इति चेत् तत्र उच्यते न पदान्तद्विर्वचनवरे यलोपस्वरण नाम परसवर्णविधौ। अत्र परसवर्णविधिः कः? तदेव अनुस्वारस्य यै परसवर्णः, नाम यः अनुस्वारः वर्तते तस्य परसवर्णविधानं क्रियते। अतः परसवर्णविधौ कर्तव्ये। अत्र परनिमित्तः अजादेशः यः वर्तते सः स्थानिवन्न भवति। नाम तत्र ढि इति प्रत्ययन्निमित्तीकृत्य यः श्नमः अकारस्य यः लोपः जातः वर्तते सः लोपः स्थानिवत् न भवति इत्यर्थः। नाम अवत् न भवति इत्यर्थः। अवत् न भवति इति कृत्वा आदौ अनुस्वारः भवति, तदनन्तरं परसवर्णोऽपि भवति इत्यर्थः। अतः अस्माकं सविधे रूपं तत्र परसवर्णयुक्तं रूपम् अनुस्वारोऽपि भवति, परसवर्णः अपि तत्र जायते। परसवर्णयुक्तं रूपं तत्र लभ्यते। किं? षिण्ढि। षिण्ढि इति नाम णकारोऽपि वर्तते, डकारः अस्ति, तदनन्तरं ढि इति अस्ति। षिण्ढि इति रूपं सिद्धं भवति। तदेव कथयन्नस्ति। किम्? अत्र परसवर्णे कर्तव्ये अल्लोपो न स्थानिवत् इति। यतः तत्र परसवर्ण नाम सवर्णविधिः इत्येव। सः विधिः पूर्वसवर्णो वा भवतु परसवर्णो वा भवतु, सर्वविधः अपि सवर्णविधिः नाम पूर्वसवर्णविधिः वा परसवर्णविधिर्वा तत्र सूत्रे पठितेन सवर्णशब्देन गृह्यते इत्यर्थः। एवं खलु? न पदान्तद्विर्वचनवरे यलोपस्वरसवर्ण इति। सवर्णेन तत्र पूर्वसवर्णोऽपि ग्राह्यः परसवर्णोऽपि ग्राह्यः इति। अतः किमुक्तवान्? अत्र परसवर्णे कर्तव्ये अल्लोपो न स्थानिवत्। तदेव नाम अकारः व्यवधानीभूतः यदा न भवति तदैव खलु परतः य एव अनुस्वारस्य यै परसवर्णः इत्यस्य कृते तत्र यै इति प्रत्याहारः परतः लभ्यते न वा? अतः तत्र सवर्णविधौ परनिमित्तः अजादेशः स्थानिवद् प्राप्नोति। नाम परनिमित्तस्य अजादेशस्य स्थानिवद्भावः यः प्राप्नोति अचः परस्मिन् पूर्वविधौ इत्यनेन सूत्रेण तस्य स्थानिवद्भावस्य निषेधः नपदान्त इत्यादिना सूत्रेण क्रियते। अतः सवर्णविधौ निषेधस्य इदम् उदाहरणं। समीचीनम् इति साधितम्। एतावान् विषयः यः अस्माभिः षिण्ढि इत्यस्य प्रक्रियापूर्वकमत्र अवगतः सः दृढं बुद्धौ स्थापनीयः। यथा अग्रिमः कश्चन विचारः एतेन विचारेण सम्बद्धः वर्तते।
यद्यपि अग्रिमः विचारः सद्यः बुद्धिगतः न स्यात् तर्हि अपि चिन्ता न कर्तव्या। मुख्यः विचारः तु जातः, परन्तु अग्रे यः विचारः अस्ति सः विचारः रुचिकरः अपि अस्ति, अपि च नितान्तम् शास्त्रस्य अध्ययनाय उपयोगाय सः विचारः भविष्यति। तं विचारं वयं श्वः एव द्रक्ष्यामः। अद्य तावत् अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अच्सन्धिप्रकरणस्य 13 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।